अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत
राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं
मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं
वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं वासेवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तकाञ्जलिं
मस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र
मस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अत्र यत्र रघुनाथकीर्तनं तत्र
तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृत्यमस्तिकाञ्जलिं वास्यवारी परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अत्र यत्र रघुनाथकीर्तनं तत्र